श्रीमद्भागवत महापुराणं द्वितीयस्कन्धः अथ पञ्चमोऽध्यायः ऐन्दावद् अध्यायं पडैप्पै वर्णितल्। नारद उवाच देवदेव नमस्तेऽस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यदसृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः करामलकवत् विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकः सृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसेतानि न पराभावयन् स्वयम् आत्मशक्तिमवष्टभ्य ऊर्णनाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन्नापरं न समं विभो नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः स भवान् अचरद्घोरं यत्तपस्सु समाहितः तेन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञसकलेश्वर विजानीहि यतैवेदम् अहं बुद्ध्येऽनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्तः एतावत् त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्कोऽग्निर्यथा सोमो यतक्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ध्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षापथे मुया विमोहिता विकथन्ते ममाहमिति धुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः नारायणपरा वेदा देवा नारायणाङ्गजाः नारायणपरा लोका नारायणपरा मखाः नारायणपरो योगो नारायणपरं तपः नारायणपरं ज्ञानं नारायणपरा गतिः तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोऽहं मीक्षयैवाभिचोदितः सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैस्त्रिभिरेभिरतोक्षजः सलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालकर्मस्वभावं च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विबुभूषुरुपाददे कालाद् गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् महतस्तु विकुर्वाणात् रजःसत्त्वोपबृंहितात् तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्रिधा
वैकारिकस्तैजसश्च धर्मसश्चेति यद्भिता द्रव्यशक्तिक्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसादभिभूताधेर्विकुर्वाणादभून्नभः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टुदृश्ययोः नभसोऽथ विकुर्वाणात् अभूत्स्पर्शगुणो निलः परान्वयाच्छब्दवांश्च प्राणवोजस्सहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत्स्पर्शशब्दवत् तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकं रूपवत्स्पर्शवच्छाम्बो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्बसो गन्धवानभूत् परान्वयात् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिक्वातार्कप्रचेतोष्विवह्नीन्द्रोपेन्द्रमित्रकाः तैजसा तु विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्तिक्रियाशक्तिर्बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वग्घ्राणकृग्जिह्वा वाग्धोर्मेढ्राङ्घ्रिपायवः यदैते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदा यतननिर्माणे नश्येकुर्ब्रह्मवित्तम तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयम् कालकर्मस्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्मात् अण्ढं निर्भित्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्याधिभिरतः सप्त सब्धोत्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः पूर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूढभिः सत्यलोकस्तु ब्रह्मलोकसनातनः तत्कट्यां चातलं क्लिप्तं ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु कुल्फाभ्यां प्रपताभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूलोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः। हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। कृष्णार्पणमस्तु। हरिः ओं। श्रीगुरुभ्यो नमः।